ओम श्री परमात्मने नमः। श्री यादवेन्द्र तीर्थस्तुतिः। श्री श्रीमद्विजयीन्द्राणां करकञ्जसमुद्भवान् वन्दे श्रीमद्यादवेन्द्र सद्गुरून् सद्गुणाम्बुधीन्। श्रीकाशीमठसंस्थान प्रप्रथमगुरून् मुदा वन्दे शिष्यजनाम्बोधि शुभोदयशशीनखम्। यदन्तरङ्गमभवत् शारदाम्बुजनिर्मलं रमावल्लभपादाब्ज नित्यकैङ्कर्यपावनम्। पूर्णेन्दुवदनं येषां भवसन्तापनाशनं दिव्यानन्दप्रदं चैव दर्शनेनैव केवलम्। वाग्देवता सुप्रसन्ना येषां वाचि सदा स्थिता मधुरा सुखदा रम्या तान् सद्गुरुवरान् भजे। विरक्तिभक्तिसम्पन्नान् सर्वशास्त्रविशारदान् शिष्यवात्सल्यसम्पूर्णान् तान् सद्गुरुवरान् भजे। वसिष्ठो यदि वर्याणां सुराणां च यदा विधिः धर्मपीठाधीश्वराणां यादवेन्द्रगुरुस्तथा। श्रीकाशीमठसंस्थानं प्रसिद्धं महदेव च यत्कृपातो भवत् श्रीमद् यादवेन्द्रान् गुरून् भजे। श्रीयादवेन्द्राः वरसद्गुणेन्द्याः कृतापराधेषु दया विधेया क्षमातु कार्येति च प्रार्थयामः। वन्दामहे सन्दतकन्धराश्च। इति श्रीमत्सुधीन्द्रतीर्थकृतां श्रीयादवेन्द्रस्तुतिः सम्पूर्णा।